अस्य श्री हनुमत्कवचस्तोत्र महामन्त्रस्य वसिष्ठ ऋषिः अनुष्टुप् छन्दः श्री हनुमान देवता मारुतात्मज इति बीजम् अंजनासूनुरिति शक्तिः वायुपुत्र इति कीलकम् हनुमत्प्रसाद सिद्ध्यर्थे जपे विनियोगाः। उल्लङ्घ्य सिन्धो सलिलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। उद्यतादित्यसङ्काशम् उदारभुजविक्रमं कन्दर्पकोटिलावण्यं सर्वविद्याविशारदं श्रीरामहृदयानन्दं भक्तकल्पमहीरुहम् अभयं वरदं दोर्भ्यां कलये मारुतात्मजं श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने पादौ वायुसुतः पातु रामदूतस्तदङ्गुलिः गुल्फौ हरीश्वरः पातु जङ्घे चार्णवलङ्घनः जानुरी मारुतिः पातु उरूपात्वसुरान्तकः गुह्यं वज्रतनुः पातु जघनं तु जगद्धितः अञ्जनेयः कटिं पातु नाभिं सौमित्रिजीवनः उदरं पातु हृद्गेहि हृदयं च महाबलः वक्षोवालायुधः पातु स्तनौ चामितविक्रमः पार्श्वौ जितेन्द्रियः पातु बाहु सुग्रीवमन्त्रकृत् करावक्ष जयी पातु हनुमांश तदङ्गुलिः पृष्ठं भविष्यद्ब्रह्मा च स्कन्धौ मतिमतां वराः कण्ठं पातु कपिश्रेष्ठो मुखं रावणदर्पः वक्त्रं च वक्तृप्रवणो नेत्रे देवगणस्तुतः ब्रह्मास्त्रसन्मानकरो भ्रुवौ मे पातु सर्वदा कामरूपः कपोले मे फालं वज्रनखोऽवतु शिरो मे पातु सततं जानकीशोकनाशनः श्रीरामभक्तप्रवर पातु सर्वकलेबरं मां हिं पातु सर्वज्ञ पातु रात्रौ महायशः विवस्वदन्ते वासी च सन्ध्ययोः पातु सर्वदा ब्रह्मादिदेवता दत्तवरः पातु निरन्तरं य इदं कवचं नित्यं पठेश्च शृणुयान्नरः दीर्घमायुरवाप्नोति बलं दृष्टिं च विन्दति पादाक्रान्ता भविष्यन्ति पठतस्तस्य शत्रवः स्थिरां सुकीर्तिमारोग्यं लभते शाश्वतं सुखम् इति निगदितवाक्यवृत्ततुभ्यं सकलमपि स्वयमाञ्जनेयवृत्तम् अपि निजजनरक्षणैकदीक्षो वशगतदीय महामनुप्रभावः इति श्री हनुमत्कवचम्।